दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां संगो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं चित्तं आदधामि त्रिरत्नस्य तेजसा मम जीवनं प्रकाशते निर्वाणस्य सुगन्धो वहति शीतलवात इव मनसि दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी बुद्धो मां पथं दर्शयति धम्मो मां विमोचयति संघो मामालिङ्गति मम भयाविलयं यान्ति अहिंसा हि परमं धर्मं करुणा हृदयस्य वसति मैत्रीं वितरति लोके शत्रुमित्रभिदवर्जिता धम्मस्य सौन्दर्यम् एतत् बुद्धस्य उपदेशः संघे शक्ति एकत्वे सह धर्मं चराम्यहम् सम्बुद्धवन्दनाहोऽसि अनन्तज्ञानसागरः तव स्मितं चन्द्रदीप्तिः तव वचनं जीवनामृतम् अहं ते चरणयो पतामि मम अभिलाषा शुद्धोऽस्तु तव कृपया एव संसारं बन्धात् मुच्येऽहम् यदा मोहसञ्जायते मनो नश्यति दैन्येन तदा बुद्धस्य नाम श्रवणं शान्तिं ददाति हृदयाय धर्मस्य पठनं दीपः प्रज्ञानतमशनाशकः संगस्य सहवासः पुण्यजीवनस्य बीजम् स्मरिष्यामि बुद्धं यदा श्वासगच्छति आगच्छति स्मरिष्यामि धर्मं यदा मनो विचलति स्मरिष्यामि संगं यदा अहम् एकाकी भवामि एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि मङ्गलं बुद्धस्य जन्मं मङ्गलं बुद्धस्य ध्यानं मङ्गलं बुद्धस्य वचनं मङ्गलं तस्य करुणा धर्मो मङ्गलं लोके सत्यं च शान्तिश्च संघो मङ्गलम् एकत्वं च सद्भावना तव पादकमलयो निनदः
हृदयस्य तालम् तव मार्गस्य ध्वनि मम जीवनस्य गीतम् अहं धीरं पदं पदं चरामि अनासक्तो लोकधर्मेषु यदा चित्तं प्रसन्नं भवति तदा संसार शून्यते कर्मस्य नियमं पश्यामि यथा बीजं तथा फलम् अशुभं कर्म त्यजामि शुभं कर्म वर्धयामि बुद्धशिक्षां ददाति धम्मः मार्गं विशदयति सङ्घः प्रेरणां ददाति अहं त्रयो साक्षी भवामि लोकदुःखमय इति बुद्ध प्रथमम् उपदिशति दुःखस्य कारणं तृष्णेति मनसि स्पष्टं भवति दुःखनिरोधः सम्भवति यदा मनो निर्मलं भवति मार्गोऽष्टाङ्गो मङ्गलः मोक्षस्य द्वारम् उद्घाटयति बुद्धो लोकस्य दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां सङ्गो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं चित्तं आदधामि त्रिरत्नस्य तेजसा मम जीवनं प्रकाशते निर्वाणस्य सुगन्धो वहति शीतलवात इव मनसि दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी बुद्धो मां पथं दर्शयति धम्मो मां विमोचयति सङ्घो मामालिङ्गति मम भयाविलयं यान्ति अहिंसा हि परमं धर्मं करुणा हृदयस्य वसति मैत्रीं वितरति लोके शत्रुमित्रभिदवर्जिता एतद्धम्मस्य सौन्दर्यम् एतत् बुद्धस्य उपदेशः सङ्घे शक्ति एकत्वे सह धर्मं चराम्यहम् सम्बुद्धवन्दनाहोऽसि अनन्तज्ञानसागरः तव स्मितं चन्द्रदीप्तिः तव वचनं
कृपया एव संसारं बन्धात् मुच्येऽहम् यदा मोहः सञ्जायते मनो नश्यति दैन्येन तदा बुद्धस्य नाम श्रवणं शान्तिं ददाति हृदयाय धर्मस्य पठनं दीपः प्रज्ञानतमशनाशकः सङ्गस्य सहवासः पुण्यजीवनस्य बीजम् स्मरिष्यामि बुद्धं यदा श्वासः गच्छति आगच्छति स्मरिष्यामि धर्मं यदा मनो विचलति स्मरिष्यामि सङ्गं यदा अहम् एकाकी भवामि एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि मङ्गलं बुद्धस्य जन्मं मङ्गलं बुद्धस्य ध्यानं मङ्गलं बुद्धस्य वचनं मङ्गलं तस्य करुणा धर्मो मङ्गलं लोके सत्यं च शान्तिश्च सङ्घो मङ्गलम् एकत्वं च सद्भावना तव पादकमलयो निनदः मम हृदयस्य तालम् तव मार्गस्य ध्वनि मम जीवनस्य गीतम् अहं धीरं पदं पदं चरामि अनासक्तो लोकधर्मेषु यदा चित्तं प्रसन्नं भवति तदा संसार शून्यते कर्मस्य नियमं पश्यामि यथा बीजं तथा फलम् अशुभं कर्म त्यजामि शुभं कर्म वर्धयामि बुद्धशिक्षां ददाति धम्मः मार्गं विशदयति सङ्घः प्रेरणां ददाति अहं त्रयो साक्षी भवामि लोकदुःखमय इति बुद्ध प्रथमम् उपदिष्टि दुःखस्य कारणं तृष्णेति मनसि स्पष्टं भवति दुःखनिरोधः सम्भवति यदा मनो निर्मलं भवति मार्गोऽष्टाङ्गो मङ्गलः मोक्षस्य द्वारम् उद्घाटयति बुद्धो लोकस्य दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां सङ्गो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं
आदधामि त्रिरत्नस्य तेजसा मम जीवनं प्रकाशते। निर्वाणस्य सुगन्धो वहति शीतलवात इव मनसि। दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी। बुद्धो मां पथं दर्शयति धम्मो मां विमोचयति। सङ्घो मामालिङ्गति मम भयाः विलयं यान्ति। अहिंसा हि परमं धर्मं करुणा हृदयस्य वसति। मैत्रीं वितरति लोके शत्रुमित्रभिदवर्जिता। धम्मस्य सौन्दर्यम् एतत् बुद्धस्य उपदेशः। सङ्घे शक्ति एकत्वे सह धर्मं चराम्यहम्। सम्बुद्धवन्दनाहोऽसि अनन्तज्ञानसागरः। तव स्मितं चन्द्रदीप्तिः तव वचनं जीवनामृतम्। अहं ते चरणयो पतामि मम अभिलाषा शुद्धोऽस्तु। तव कृपया एव संसारं बन्धात् मुच्येऽहम्। यदा मोहसञ्जायते मनो नश्यति दैन्येन। तदा बुद्धस्य नाम श्रवणं शान्तिं ददाति हृदयाय। धर्मस्य पठनं दीपः प्रज्ञानतमशनाशकः। सङ्गस्य सहवासः पुण्यजीवनस्य बीजम्। स्मरिष्यामि बुद्धं यदा श्वासगच्छति आगच्छति। स्मरिष्यामि धर्मं यदा मनो विचलति। स्मरिष्यामि सङ्गं यदा अहम् एकाकी भवामि। एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि। मङ्गलं बुद्धस्य जन्मं मङ्गलं बुद्धस्य ध्यानं। मङ्गलं बुद्धस्य वचनं मङ्गलं तस्य करुणा। धर्मो मङ्गलं लोके सत्यं च शान्तिश्च। सङ्घो मङ्गलम् एकत्वं च सद्भावना। तव पादकमलयो निनदः मम हृदयस्य तालम्। तव मार्गस्य ध्वनि मम जीवनस्य गीतम्। अहं धीरं पदं पदं चरामि अनासक्तो लोकधर्मस्य।
पश्यामि यथा बीजं तथा फलम् अशुभं कर्म त्यजामि शुभं कर्म वर्धयामि बुद्धशिक्षां ददाति धम्मः मार्गं विशदयति सङ्घः प्रेरणां ददाति अहं त्रयो साक्षी भवामि लोकदुःखमय इति बुद्धः प्रथमम् उपदिशति दुःखस्य कारणं तृष्णेति मनसि स्पष्टं भवति दुःखनिरोधः सम्भवति यदा मनो निर्मलं भवति मार्गोऽष्टाङ्गो मङ्गलः मोक्षस्य द्वारम् उद्घाटयति बुद्धो लोकस्य दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां सङ्गो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं चित्तं आदधामि त्रिरत्नस्य तेजसा मम जीवनं प्रकाशते निर्वाणस्य सुगन्धो वहति शीतलवात इव मनसि दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी बुद्धो मां पथं दर्शयति धम्मो मां विमोचयति सङ्घो मामालिङ्गति मम भयाविलयं यान्ति अहिंसा हि परमं धर्मं करुणा हृदयस्य वसति मैत्रीं वितरति लोके शत्रुमित्रभिदवर्जिता एतत् धम्मस्य सौन्दर्यम् एतत् बुद्धस्य उपदेशः सङ्घे शक्ति एकत्वे सह धर्मं चराम्यहम् सम्बुद्धवन्दनाहोऽसि अनन्तज्ञानसागरः तव स्मितं चन्द्रदीप्तिः तव वचनं जीवनामृतम् अहं ते चरणयो पतामि मम अभिलाषा शुद्धोऽस्तु तव कृपया एव संसारं बन्धात् मुच्येऽहम् यदा मोहसञ्जायते मनो न
चषकः सङ्गस्य सहवासः पुण्यजीवनस्य बीजम् स्मरिष्यामि बुद्धं यदा श्वासवच्छति आगच्छति स्मरिष्यामि धर्मं यदा मनो विचलति स्मरिष्यामि सङ्गं यदा अहम् एकाकी भवामि एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि मङ्गलं बुद्धस्य जन्मं मङ्गलं बुद्धस्य ध्यानं मङ्गलं बुद्धस्य वचनं मङ्गलं तस्य करुणा धर्मो मङ्गलं लोके सत्यं च शान्तिश्च सङ्घो मङ्गलम् एकत्वं च सद्भावना तव पादकमलयो निनदः मम हृदयस्य तालम् तव मार्गस्य ध्वनि मम जीवनस्य गीतम् अहं धीरं पदं पदं चरामि अनासक्तो लोकधर्मेषु यदा चित्तं प्रसन्नं भवति तदा संसार शून्यते कर्मस्य नियमं पश्यामि यथा बीजं तथा फलम् अशुभं कर्म त्यजामि शुभं कर्म वर्धयामि बुद्धशिक्षां ददाति धम्मः मार्गं विशदयति सङ्घः प्रेरणां ददाति अहं त्रयो साक्षी भवामि लोकदुःखमय इति बुद्ध प्रथमम् उपदिष्टि दुःखस्य कारणं तृष्णेति मनसि स्पष्टं भवति दुःखनिरोधः सम्भवति यदा मनो निर्मलं भवति मार्गोऽष्टाङ्गो मङ्गलः मोक्षस्य द्वारम् उद्घाटयति बुद्धो लोकस्य दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां सङ्गो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं चित्तम् आदधामि त्रिरत्नस्य तेजसा मम जीवनं प्रकाशते निर्वाणस्य सुगन्धो वः
शीतलवात इव मनसि दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी बुद्धो मां पथं दर्शयति धम्मो मां विमोचयति संघो मामालिङ्गति मम भयाः विलयं यान्ति अहिंसा हि परमं धर्मं करुणा हृदयस्य वसति मैत्रीं वितरति लोके शत्रुमित्रभिदवर्जिता एतद्धम्मस्य सौन्दर्यम् एतत् बुद्धस्य उपदेशः संघे शक्ति एकत्वे सह धर्मं चराम्यहम् सम्बुद्धवन्दनाहोऽसि अनन्तज्ञानसागरः तव स्मितं चन्द्रदीप्तिः तव वचनं जीवनामृतम् अहं ते चरणयो पतामि मम अभिलाषा शुद्धोऽस्तु तव कृपया एव संसारं बन्धात् मुच्येऽहं यदा मोहसञ्जायते मनो नश्यति दैन्येन तदा बुद्धस्य नाम श्रवणं शान्तिं ददाति हृदयाय धर्मस्य पठनं दीपः प्रज्ञानतमशनाशकः संगस्य सहवासः पुण्यजीवनस्य बीजम् स्मरिष्यामि बुद्धं यदा श्वासगच्छति आगच्छति स्मरिष्यामि धर्मं यदा मनो विचलति स्मरिष्यामि संगं यदा अहम् एकाकी भवामि एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि मङ्गलं बुद्धस्य जन्मं मङ्गलं बुद्धस्य ध्यानं मङ्गलं बुद्धस्य वचनं मङ्गलं तस्य करुणा धर्मो मङ्गलं लोके सत्यं च शान्तिश्च संघो मङ्गलम् एकत्वं च सद्भावना तव पादकमलयो निनदः मम हृदयस्य तालम् तव मार्गस्य ध्वनि मम जीवनस्य गीतम् अहं धीरं पदं पदं चरामि अनासक्तो लोकधर्मेषु यदा चित्तं प्रसन्नं भवति तदा संसार शून्यते कर्मस्य नियमं पश्यामि यथा बीजं तथा फलम् अशुभं कर्म त्यजामि शुभं कर्म वर्धयामि बुद्धशिक्षां ददाति धम्मः मार्गं विशदयति संघः प्रेरणां ददाति
बुद्धो लोकस्य दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां संगो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं चित्तं आदधामि त्रिरत्नस्य तेजसा मम जीवनं प्रकाशते निर्वाणस्य सुगन्धो वहति शीतलवात इव मनसि दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी बुद्धो मां पथं दर्शयति धम्मो मां विमोचयति संघो मामालिङ्गति मम भयाविलयं यान्ति अहिंसा हि परमं धर्मं करुणा हृदयस्य वसति मैत्रीं वितरति लोके शत्रुमित्रभिदवर्जिता एतत् धम्मस्य सौन्दर्यम् एतत् बुद्धस्य उपदेशः संघे शक्ति एकत्वे सह धर्मं चराम्यहम् सम्बुद्धवन्दनाहोऽसि अनन्तज्ञानसागरः तव स्मितं चन्द्रदीप्तिः तव वचनं जीवनामृतम् अहं ते चरणयो पतामि मम अभिलाषा शुद्धोऽस्तु तव कृपया एव संसारं बन्धात् मुच्येऽहम् यदा मोहसञ्जायते मनो नश्यति दैन्येन तदा बुद्धस्य नाम श्रवणं शान्तिं ददाति हृदयाय धर्मस्य पठनं दीपः तज्ज्ञानतमशनाशकः संगस्य सहवासः पुण्यजीवनस्य बीजम् स्मरिष्यामि बुद्धं यदा श्वासवच्छति आगच्छति स्मरिष्यामि धर्मं यदा मनो विचलति स्मरिष्यामि संगं यदा अहम् एकाकी भवामि एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि मङ्गलं बुद्धस्य जन्मं मङ्गलं बुद्धस्य ध्यानं मङ्गलं बुद्धस्य वचनं मङ्गलं तस्य करुणा धर्मो मङ्गलं लोके सत्यं च शान्तिश्च संघो मङ्गलम् एकत्वं च सद्भावना तव पादकमलयो
यथा बीजं तथा फलम् अशुभं कर्म त्यजामि शुभं कर्म वर्धयामि बुद्धशिक्षां ददाति धम्मः मार्गं विशदयति सङ्घः प्रेरणां ददाति अहं त्रयो साक्षी भवामि लोकदुःखमय इति बुद्धः प्रथमम् उपदिशति दुःखस्य कारणं तृष्णेति मनसि स्पष्टं भवति दुःखनिरोधः सम्भवति यदा मनो निर्मलं भवति मार्गोऽष्टाङ्गो मङ्गलः मोक्षस्य द्वारम् उद्घाटयति बुद्धो लोकस्य दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां सङ्गो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं चित्तं आदधामि त्रिरत्नस्य तेजसा मम जीवनं प्रकाशते निर्वाणस्य सुगन्धो वहति शीतलवात इव मनसि दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी बुद्धो मां पथं दर्शयति धम्मो मां विमोचयति सङ्घो मामालिङ्गति मम भयाविलयं यान्ति अहिंसा हि परमं धर्मं करुणा हृदयस्य वसति मैत्रीं वितरति लोके शत्रुमित्रभिदवर्जिता एतत् धम्मस्य सौन्दर्यम् एतत् बुद्धस्य उपदेशः सङ्घे शक्ति एकत्वे सह धर्मं चराम्यहम् सम्बुद्धवन्दनाहोऽसि अनन्तज्ञानसागरः तव स्मितं चन्द्रदीप्तिः तव वचनं जीवनामृतम् अहं ते चरणयो पतामि मम अभिलाषा शुद्धोऽस्तु तव कृपया एव संसारं बन्धात् मुच्येऽहम् यदा मोहसञ्जायते मनो नश्यति दैन्येन तदा बुद्धस्य नाम श्रवणं शान्तिं ददाति हृदयाय धर्मस्य पठनं दीपः तज्ज्ञानतमशनाशकः सङ्ग
सङ्गस्य सहवासः पुण्यजीवनस्य बीजम् स्मरिष्यामि बुद्धं यदा श्वासवच्छति आगच्छति स्मरिष्यामि धर्मं यदा मनो विचलति स्मरिष्यामि सङ्गं यदा अहम् एकाकी भवामि एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि मङ्गलं बुद्धस्य जन्मं मङ्गलं बुद्धस्य ध्यानं मङ्गलं बुद्धस्य वचनं मङ्गलं तस्य करुणा धर्मो मङ्गलं लोके सत्यं च शान्तिश्च सङ्घो मङ्गलम् एकत्वं च सद्भावना तव पादकमलयो निनदः मम हृदयस्य तालम् तव मार्गस्य ध्वनि मम जीवनस्य गीतम् अहं धीरं पदं पदं चरामि अनासक्तो लोकधर्मेषु यदा चित्तं प्रसन्नं भवति तदा संसार शून्यते कर्मस्य नियमं पश्यामि यथा बीजं तथा फलम् अशुभं कर्म त्यजामि शुभं कर्म वर्धयामि बुद्धशिक्षां ददाति धम्मः मार्गं विशदयति सङ्घः प्रेरणां ददाति अहं त्रयो साक्षी भवामि लोकदुःखमय इति बुद्ध प्रथमम् उपदिष्टि दुःखस्य कारणं तृष्णेति मनसि स्पष्टं भवति दुःखनिरोधः सम्भवति यदा मनो निर्मलं भवति मार्गोऽष्टाङ्गो मङ्गलः मोक्षस्य द्वारम् उद्घाटयति बुद्धो लोकस्य दीपो भवति करुणा दहति तमः धर्मो मार्गः प्रशान्तानां सङ्गो हृदयस्य आधारः अहं शरणं गच्छामि निश्चलं चित्तं दधामि त्रिरत्नस्य तेजसा मम
मम जीवनं प्रकाशते। निर्वाणस्य सुगन्धो वहति शीतलवात इव मनसि। दुःखस्य मूलं पश्यामि तृष्णादावाग्निरूपिणी। बुद्धो मां पथं दर्शयति, धम्मो मां विमोचयति, सङ्घो मामालिङ्गति। मम भयाः विलयं यान्ति। अहिंसा हि परमं धर्मं, करुणा हृदयस्य वसति। मैत्रीं वितरति लोके, शत्रुमित्रभेदवर्जिता। एतद्धम्मस्य सौन्दर्यम्, एतत् बुद्धस्य उपदेशः। सङ्घे शक्ति एकत्वे, सह धर्मं चराम्यहम्। सम्बुद्धवन्दनाहोऽसि, अनन्तज्ञानसागरः। तव स्मितं चन्द्रदीप्तिः, तव वचनं जीवनामृतम्। अहं ते चरणयो पतामि, मम अभिलाषा शुद्धोऽस्तु। तव कृपया एव संसारं बन्धात् मुच्येऽहम्। यदा मोहसञ्जायते, मनो नश्यति दैन्येन। तदा बुद्धस्य नाम श्रवणं शान्तिं ददाति हृदयाय। धर्मस्य पठनं दीपः, प्रज्ञानतमशनाशकः। सङ्गस्य सहवासः, पुण्यजीवनस्य बीजम्। स्मरिष्यामि बुद्धं, यदा श्वासगच्छति आगच्छति। स्मरिष्यामि धर्मं, यदा मनो विचलति। स्मरिष्यामि सङ्गं, यदा अहम् एकाकी भवामि। एतैर्त्रिभिः शरणैः अहं निर्भयो भविष्यामि। मङ्गलं बुद्धस्य जन्म, मङ्गलं बुद्धस्य ध्यानं, मङ्गलं बुद्धस्य वचनं, मङ्गलं तस्य करुणा। धर्मो मङ्गलं लोके, सत्यं च शान्तिश्च।
पाद